इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। आदौ मुख्याः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी श्वः साइप्रस, कनाडा, क्रोएशिया देशानां 5 दिवसीय यात्रायाः आरम्भं करिष्यति। नागरिक उड्डयन महानिदेशालयेन भारतीय विमान संघे विद्यमानानां 34 बोइंगतः 87,700 विमानानां विस्तृत निरीक्षणाय आदिष्टम्। कैलाश मानसरोवर यात्रा जून मासस्य 20 दिनांकात् प्रारभ्यते। इस्राइल ईरान देशयोः क्षेपणास्त्र आक्रमणं भवति। तल अवीव, जेरुसलेम, तेहरान च नगरेषु विस्फोटाः श्रूयन्ते स्म। अपि च दक्षिण अफ्रीका दलेन लंडन नगरस्य लॉर्ड्स क्रिकेट क्रीडाङ्गणे वर्ल्ड टेस्ट चैम्पियनशिप स्पर्धायाः निर्णायक द्वन्द्वे 5 स्तोभैः ऑस्ट्रेलिया दलं पराजितम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी श्वः साइप्रस, कनाडा, क्रोएशिया देशानां 5 दिवसीय यात्रायाः आरम्भं करिष्यति। प्रधानमन्त्री मोदी श्वः साइप्रस देशस्य राष्ट्रपतेः निकोस क्रिस्टोडोलिडिस् इत्यस्य आमन्त्रणेन साइप्रस देशस्य आधिकारिक यात्रायां करिष्यति। दशकद्वये भारतीय प्रधानमन्त्रिणः साइप्रस देशस्य प्रथमा यात्रा भविष्यति। स्वस्य यात्रायाः द्वितीय पादे कनाडा देशस्य प्रधानमन्त्रिणः मार्क कार्नी इत्यस्य आमन्त्रणेन श्रीमोदी G7 शिखर सम्मेलने भागं ग्रहीतुं कनाडा देशस्य कनानास्किस् नगरं गमिष्यति। G7 शिखर सम्मेलने प्रधानमन्त्री 6. वारं भागं स्वीकरिष्यति। स्वीय यात्रायाः अन्तिमचक्रे प्रधानमन्त्री मोदी क्रोएशिया देशस्य आधिकारिक यात्रां करिष्यति। भारतीय प्रधानमन्त्रिणः क्रोएशिया देशस्य प्रथमा यात्रा भविष्यति, यत् द्विपक्षीय सम्बन्धेषु महत्वपूर्णा सिद्धा भविष्यति। प्रधानमन्त्रिणः त्रयाणां राष्ट्राणां यात्रा साइप्रस नगरात् प्रारभ्यते। नागरिक उड्डयन मन्त्री राममोहन नायडुः अद्य उक्तवान् यत् नागरिक उड्डयन महानिदेशालयेन भारतीय विमान संघे विद्यमानानां 34 बोइंगतः विमानोत्पादकानां 87,700 विमानानां विस्तृतेन निरीक्षणाय आदिष्टम्। तेषु इदानीं 8 निरीक्षितानि। We do have a very robust protocol which we follow every time. But when the incident happened, we also felt that there is a need to do an extended surveillance into the Boeing 787 series. With immediate urgency, all of them are going to be done. And furthermore, as the investigation is going to proceed and the report is going to come, whatever necessary steps are needed to be taken, we are going to ensure that without any hesitation, we are going to improve every necessary thing that is going to come our way to improve the safety. कैलाश मानसरोवर यात्रिणां प्रथमः समूहः श्वः सिक्किमस्य राजधानीं गंगटोक नगरं सम्प्राप्स्यति। मुख्यमन्त्री प्रेम सिंह तामांग नाथुला दर्रेतः यात्रायै प्रस्थानं कारयिष्यति। 5 वर्षस्य अनन्तरं जून मासस्य 20 दिनांकात् यात्रा आरभ्यते। पर्यटन नागरिक विमान विभागस्य अतिरिक्त मुख्य सचिवः CS रावः आकाशवाणी माध्यमेन अवदत् यत् तीर्थयात्रिणां प्रत्येकं समूहः 11-12 दिवसेषु कैलाश मानसरोवर यात्रां सम्पन्नं करिष्यति। इस्राइल ईरान देशयोः क्षेपणास्त्र आक्रमणं भवति। तल अवीव, जेरुसलेम, तेहरान च नगरेषु विस्फोटाः श्रूयन्ते स्म, यत्र न्यूनातिन्यूनं 3 जनाः मृताः, दर्जनशः जनाः आहताश्च। अपरपक्षे ईरानस्य राज्यसञ्चारमाध्यमेषु इस्राएलेन आक्रमणेषु ईरान सशस्त्र सेनायाः जनरल स्टाफस्य उपसेनापतिद्वयं मृतम् इति सूचना दत्ता। ईरान देशे इस्राएल देशस्य आक्रमणेषु वरिष्ठ सैन्य अधिकारिभिः सह न्यूनातिन्यूनं 78 जनाः मृताः।
ईरान देशः परमाणु विषये अमेरिका देशेन सह वार्तालापं निरन्तरं कर्तुं न स्वीकृतवान्। इस्राएल देशस्य अद्य पर्यन्तं बृहत्तमस्य सैन्य आक्रमणस्य अनन्तरं परमाणु कार्यक्रमस्य विषये वार्ता निरर्थिका इति ईरान देशेन उक्तम्। पूर्वं ईरान देशेन इस्राएल देशस्य आक्रमणेषु अमेरिका देशः अपि सम्मिलितः अस्ति इति आरोपः प्रदत्तः आसीत्, किन्तु अमेरिका देशः तत् न अङ्गीकृतवान्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। समम् एव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज़ ऑन AIR मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। अहमदाबादे एयर इंडिया विमान दुर्घटनायाः परीक्षणार्थं सर्वकारेण उच्चस्तरीय बहुविषयकसमितिः निर्मिता। मृतानां संख्या 4,200 यावत् वर्धिता। अहमदाबादे एयर इंडिया विमानस्य विनाशकारिण्यां दुर्घटनायां मृतानां संख्या 4,200 यावत् अभवत्। विमाने 240,200 जनाः आसन्, येषु 69,100 भारतीयाः, 53 ब्रिटिश राष्ट्रियाः, 7 पुर्तगालदेशीयाः, 1 कनाडादेशस्य नागरिकः, 12 चालकदलस्य सदस्याश्च आसन्। एकः एव व्यक्तिः भारतीयमूलस्य आङ्ग्लदेशीयः जीवितः। दुर्घटनायाः कारणं ज्ञातुम् अन्वेषणं प्रचलति। विमानदुर्घटना अन्वेषण ब्यूरो इत्यस्य दलेन विमानस्य ब्लैक बॉक्स इति निगृहीतं, यत् औपचारिकरूपेण फ्लाइट डेटा रिकॉर्डर रूपेण प्रसिद्धम्। प्रशासनं मृतानां परिवारेभ्यः यथाशक्ति सहायतां प्रयच्छति। साहाय्योद्धार प्रयासानां समन्वयनार्थं नागरिकचिकित्सालये अहोरात्रं नियन्त्रणकक्षः स्थापितः। शोकग्रस्त परिवारस्य साहाय्यार्थं निवासस्थानस्य परिवहनस्य च व्यवस्था अपि कृता। पीडितानां सम्मानार्थं राज्ये सर्वत्र शोकसभा, सामूहिक प्रार्थना सभाश्च आयोज्यन्ते। एकतायाः दृढप्रदर्शने जनाः अपि रक्तदानार्थं सर्वथा साहाय्यं च दातुं बहुसंख्येन अग्रे आगच्छन्ति। सरकार से बहुत बड़ी संख्या में फॉरेंसिक एक्सपर्ट्स की मदद यहाँ पे भेजी गई है। इसी के साथ गुजरात सरकार के भी 36 जितने फॉरेंसिक एक्सपर्ट लगातार दिन रात इस पे काम कर रहे हैं। मेडिकल प्रवेशाय राष्ट्रीय पात्रता सह प्रवेश परीक्षा इत्यस्य परिणामः अद्य घोषितः। स्कोर कार्ड परीक्षायाः आधिकारिक वेबसाइट मध्ये NEET.nic.in इत्यत्र उपलब्धम्। विदेश मन्त्रालयेन भारतीय नागरिकाः ईरान देशे भारतीय मूलजनाश्च भारतीय दूतावासस्य आपत्कालिक संख्याभिः साहाय्यार्थं सम्पर्कं कर्तुम् उक्ताः। एताः संख्याः सन्ति 981281091115। पूर्वं दूतावासेन आग्रहः कृतः यत् सर्वे भारतीय नागरिकाः भारतीय मूलजनाश्च सतर्काः भवन्तु, अनावश्यक क्रियाकलापान् परिहरन्तु, दूतावासस्य सामाजिक माध्यमेन नियमस्य अनुसरणं कुर्वन्तु, स्थानीय अधिकारिणां सुरक्षा प्रावधानस्य अनुसरणं कुर्वन्तु इति। दक्षिण अफ्रीका दलेन 27 वर्षेषु प्रथमं वारं ICC उपाधिः विजितः। लण्डन नगरस्य लॉर्ड्स क्रिकेट क्रीडाङ्गणे 25,200 वर्षस्य वर्ल्ड टेस्ट चैम्पियनशिप स्पर्धायाः निर्णायकद्वन्द्वे 5 स्तोभैः ऑस्ट्रेलिया दलं पराजितम्। सुरुचि सिंहः जर्मनी देशे लक्ष्यभेद शूटिंग विश्व कप इत्यत्र महिलानां 10 मीटर एयर पिस्टल इति स्पर्धायाः निर्णायकचक्रे स्वर्णपदकं प्राप्तवती। वायव्य भारते आगामिषु केषुचित् दिवसेषु तापतरङ्गस्य स्थित्यां परिष्कारस्य अपेक्षा अस्ति। प्रियाः श्रोतारः, संस्कृत जगता सम्बद्धैः विभिन्नैः क्रियाकलापैः सम्बलितस्य संस्कृत साप्ताहिकी इति विशिष्ट कार्यक्रमस्य प्रसारणम् आकाशवाण्याः FM गोल्ड प्रवाहिकातः श्वः मध्याह्ने 1:30 भविष्यति। भवन्तः सर्वे यथा कालं श्रोतुं प्रभवन्ति इति वार्ताः।